గారు నేను నీళ్ళు పోస్తాను మీ చేతుల కింద వారి చేతులు వచ్చింది ఈ ఈశాన్య పర్యంతం మొత్తం ఈశాన్య 5 గ్లాసులు పోయాము गातु यज्ञाय औपाल ओम गातु यज्ञाय गातु यज्ञपतये स्वस्तिर्मानुषेभ्यः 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 ऊर्ध्वञ्जिगातभेषजं यन्नो अस्तु जपदे यञ्चदुष्पदे ओम शान्ति शान्ति शान्तिः सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपाद सभूमिं विश्वतो व्रत्वा अत्यतिष्ठदशाङ्गुलं पुरुष एवेदकं सर्वं यत्भूतं यच्छभूर्यः उतामृतत्वशेषानः यदन्नेनातिरोहति मम पైన అవపారగా यदन्नेनातिरोहति एतावानस्य महिमा अतोऽध्यायागुस्य पूरुषः अदोश्रीश्वभूतानि श्रीपादस्यामृतदिवे श्रीपादोर्धोरे पुरुषः अदोश्रीनो भवासुरः तदोदिक्पुण्यग्रामतो शासनानकले अधे राजनानजने अभि तस्मात् विराट जायिता विराजो अधिपूरुषः जातोऽत्यर्चितः पश्चात्मो विमधोपरः यत्पुरुषेण हरिषाः देवा यज्ञमतन्वता मतन्तोऽस्याजिदाज्यो ग्रीष्म इद्म शरद्धरिः सप्तास्यासन् परिधयः त्रिसप्तसमिधकृताः देवा यद्यज्ञं तन्वानाः अपत्पुरुषं वधो संयज्ञं परिहितः यज्ञं परिहित प्रोक्षन् पुरुषं जातमकृतः तेन देवा अयजन्ता साध्यारचयस्ये तस्मात् यज्ञात् सर्वहुतः ओम यजमानस्य नूतन गृहप्रवेश गृहारम्भाधिकारसिद्ध्यर्थं फलसिद्ध्यर्थं दिष्टुं आभोरिष्याम योभवस्तान भोर्जेतुधात्र मकेरण यजक्षते योगच्योतमोर दक्षस्य भागे देहनः उचतिरिव मातरः तस्मारङ्गमामो यक्षया यजन्मधा आपो जनयधाजनः वाक्प्रतिदेवताभिर्मः शुद्धोदकस्मनुस्मि स्थानानप्रसिद्धा आचमनीयसत्मे नमस्कृतामि